गिरीश नरेश परेश महेश विलेशय भूषण भो। ईश गिरीश नरेश परेश महेश विलेशय भूषण भो। सांब सदा शिव शंभो शंकर सांब सदा शिव शंभो शंकर। शरणं मे तव चरणयुगं शरणं मे तव चरणयुगं शरणं मे तव चरणयुगं शरणं मे तव चरणयुगम्। उभया दिव्य सुमंगल विग्रह या लिंगित वामांग विभो। उभया दिव्य सुमंगल विग्रह या लिंगित वामांग विभो। सांब सदा शिव शंभो शंकर सांब सदा शिव शंभो शंकर। शरणं मे तव चरणयुगं शरणं मे तव चरणयुगं शरणं मे तव चरणयुगं शरणं मे तव चरणयुगम्। ऋषिवर मानस हंस चराचर जनन स्थिति लय कारण भो। ऋषिवर मानस हंस चराचर जनन स्थिति लय कारण भो। सांब सदा शिव शंभो शंकर सांब सदा शिव शंभो शंकर। शरणं मे तव चरणयुगं शरणं मे तव चरणयुगं शरणं मे तव चरणयुगं शरणं मे तव झनुतक झंकिनु झनुतत किटतक शब्दैर नटसि महानट भो। झनुतक झंकिनु झनुतत किटतक शब्दैर नटसि महानट भो। सांब सदा शिव शंभो शंकर सांब सदा शिव शंभो शंकर। शरणं मे तव चरणयुगं शरणं मे तव चरणयुगं शरणं मे तव चरणयुगं शरणं मे तव बलमारोग्यं चायुस्तद्गुण रुचिताञ्चिरं प्रदेहि विभो। बलमारोग्यं चायुस्तद्गुण रुचिताञ्चिरं प्रदेहि विभो। सांब
सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम् शरणं मे तव चरणयुगम् शरणं मे तव चरणयुगम् शरणं मे तव चरणयुगम् षडूर्मि षड्विकार हर सन्मुख षण्मुख जनक विभो षडरिपु षडूर्मि षड्विकार हर सन्मुख षण्मुख जनक विभो साम्ब सदाशिव शम्भो शङ्कर साम्ब सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम् शरणं मे तव चरणयुगम् शरणं मे तव चरणयुगम् शरणं मे तव चरणयुगम् सत्यं ज्ञानमनन्तं ब्रह्मेत्येतल्लक्षणलक्षितभो सत्यं ज्ञानमनन्तं ब्रह्मेत्येतल्लक्षणलक्षितभो साम्ब सदाशिव शम्भो शङ्कर साम्ब सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम् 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 नमः शिवाय नमः शिवाय नमः शिवाय गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् महागणपतये नमः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। हरिः ॐ। ध्यायेन्नित्यं महेशं रजतगिरिनिभम् चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नम् पद्मासीनं समन्तात्
स्तुतममरगणैः व्याघ्रकृत्तिं वसानम् विश्वाद्यं विश्वबीजं निखिलभयहरम् पञ्चवक्त्रं त्रिनेत्रम् अथ श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्याम् अनुशासनपर्वणि दानधर्मे महादेवसहस्रनामस्तोत्रे षोडशोऽध्यायः। ॐ नमः शिवाय। वासुदेव उवाच ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षिर्नाम संग्रहमादित। उपमन्युरुवाच ब्रह्मप्रोक्तैर्षिप्रोक्तैर्वेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मनां यथोक्तैः साधुविख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम्। श्रुति सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म ब्रह्म प्रोक्तं सनातनम्। वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयेणं भवन् देवं भक्तस्त्वं परमेश्वरम्। तेन ते श्राशयिष्यामि यत्तद्ब्रह्म सनातनम् न शक्यं विस्तरात् कृष्णं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतीनाम् अपि वर्षशतैरपि यस्यादिर्मध्यमन्तश्च सुरैरपि न गम्यते। कस्तस्य शक्नुयाद् वक्तुं गुणान् कार्त्स्न्येन माधव किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्ष्ये प्रसादात् तस्य धीमतः अप्राप्य तु ततोऽनुज्ञां न शक्यस्तोतुमीश्वरः। यदा तेनाभ्यनुज्ञात स्तुतो वै स तदा मया अनादिर्निधनस्याहं जगद्योनेर्महात्मनः। नाम्नां कञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः। शृणु नाम्नाञ्चयं कृष्ण यदुक्तं पद्मयोनिना दशनामसहस्राणि यान्याहः प्रपितामहः तानि निर्मथ्य मनसा दध्नो घृतमिवोद्धृतं। गिरेः सारं यथा हेम पुष्पसारं यथा मधुः घृतात्सारं यथा मण्डस्तथैतत्सारमुद्धृतं। सर्वपापापहमिदं चतुर्वेदसमन्वितं प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव भक्षोघ्नं पावनं महत्। इदं भक्ताय दातव्यं श्रद्दधानास्तिकाय च नाश्रद्दधानरूपाय नास्तिकायाजितात्मने। यश्चाभ्यसूयते देवं कारणात्मानमीश्वरं स कृष्ण नरकं याति सह पूर्वैः सहात्मजैः। इदं ध्यानमिदं योगम् इदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यामिदमुत्तमम्। यं ज्ञात्वा अन्तकालेऽपि गच्छेत परमां गतिं पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम्। इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत्।
तदा प्रभृति चैवायम् ईश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारतः यतस्तण्डि पुरा प्रापतेन तण्डिकृतोऽभवत् सर्गाच्चैवात्र भूर्लोकं तण्डिना ह्यवतारितः सर्वमङ्गलमङ्गल्यं सर्वपापप्रणाशनं निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवं ब्रह्मणामपि यद्ब्रह्मपराणामपि यत्परम् तेजसामपि यत्तेजस्तपसामपि यत्तपः शान्तानामपि यः शान्तो द्युतीनामपि या द्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देव ऋषीणामपि यस्त्रिषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्रानामपि यो रुद्रः प्रभाप्रभवतामपि योगिनामपि यो योगी कारणानां च कारणं यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रस्तु नाम्नां सर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामान् अवाप्स्यसि। अथ शिवसहस्रनामस्तोत्रम्। ॐ स्थिरस्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दिभिः पवित्रञ्च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरद्र्या नमस्कर्ता मृगवाणार्पणो नगः महातपा घोरतपा अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमन्तपः योगी योज्य महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासाः काम एव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धन्वी वाणहस्तः कपालवान् अशनीशतघ्नी खड्गी पट्टिशी चायुधी महान् श्रुवहस्तः सुरूपश्च तेजस्तेजकरो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थकृष्ण एव च श्रृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजटी चीरवासाश्च रुद्रः सेनापतिर्विभुः
अहश्चरो नक्तञ्चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्मा स्मरावृतः कालयोगी महानादः सर्वकामश्चतुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुचरः स्वर्भाणुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपापाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रियः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुमहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थजितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्ण स्थितिर्विभुः सुतीक्ष्णदर्शनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्च सहायः कर्मकालवित् विष्णुः प्रसादितो यज्ञः समुद्रो वडवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली वैणवी पणवीताली खली कालकटङ्कट नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतूर्यनिनादी च सर्वतो ह्यपरिग्रहः व्यालरूपो गुहावासी गुहो माली तरङ्गवित् त्रिदशस्त्रिकालधृक्कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो ह्यतुल्यो यज्ञभागवित् सर्ववासः सर्वाचारी दुर्वासा वासवोमरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षविशारदः संग्रहो निग्रहः कर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृक् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवशोखगः रौद्ररूपोऽशुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्वावासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवत्
ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तञ्च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भवैदम्भो वश्यो वशकरो कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवच्छत्रु एव च नीतिर्ह्यनीतिशुद्धात्मा शुद्ध्यो मान्यो गतागतः बहुप्रसादसुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो ह्यतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वर्चसी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रा महाबलः महान्तको महाकर्णो महोष्ठश्च महाहनुः महानासो महाकम्बुर्महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डलीमेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य ऋक्सहस्रामिते क्षणः यजुःपादभुजो गुह्यप्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वकणकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपति स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तङ्कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च पूतवाहनसारथिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थक्रियावस्थो विश्वकर्ममतिर्ज्वरः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः कपिलः कणिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो ह्यदितिस्तार्क्ष्य सुविज्ञेयः सुशारदः परश्वधायुधो देव अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञारि स कामारि महादंष्ट्रो महायुधः बहुधा निन्दितः शर्वः शङ्करः शङ्करोधनः
अमरेशो महादेवो विश्वदेवः सुरारिहाम् अहिर्बुध्न्यो निलाभश्च चेकितानो हविस्तथा अजैकपाच्च कापालितृशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुस्कन्दो वैश्रवणस्तथा धाता शक्राश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुर्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः बिभर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः बलवांश्चोपशान्तश्च पुराणः पुन्नचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भाचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंश्च सिंहगः सिंहवाहनः प्रभवात्मा जगत्कालस्तालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनां प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परिधिपतिखेचरः संयोगो वर्धनो वृद्धो युधिवृद्ध्यो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिः पदे युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वसुधावर्तमानेज्यो वसुश्रेष्ठो महापतः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नांगो महार्णवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो वदः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशीहरसुलोचनः विस्तारो लबनः कूपस्त्रियुगः सफलोदयः त्रिलोचनो विषण्णांगो मणिविद्धो जटाधरः विन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः
तलस्तालकरस्थालि ऊर्ध्वसंहननो महान् छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयक्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षक्ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मात्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतघ्निपापशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद् ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजा स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरङ्हा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहाश्रग्वी नीलमौलिः पिनाकधृक् उमापतिरुमाकान्तो जाह्नवी भृगुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृक् सर्वपार्श्वमुखस्त्र्याक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्शिवसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गः सुसंक्षेपो विस्तरः पर्जयो नरः ऋतुः संवत्सरो मासः पक्षः संख्यासमापनः कलाकाष्ठालवामात्रा मुहूर्ताः क्षपाक्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं ह्लादनश्चैव ब्रह्मलोकपरागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणी देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजोमरः ईज्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्रीप्रसानां प्रभवो व्ययः गुहः कान्तो निजस्वर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रुर्राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतोऽर्थो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् यथा प्रधानं भगवानिति भक्त्या स्तुतो मया यन्न ब्रह्मादयो देवा विदुस्तत्त्वेन नर्षयः स्तोतव्यम् अर्चबन्धं च कस्तोष्यति जगत्पतिं
भक्त्या त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमतां वरः शिवमेभिस्तुवन् देवं नामभिः पुष्टिवर्धनैः शिवमेभिस्तुवन् देवं नामभिः पुष्टिवर्धनैः। ॐ शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ श्रीशिवार्पणमस्तु। गङ्गातरङ्गरमणीय जटाकलापं गौरी निरन्तरविभूषित वामभागं नारायणप्रियमनङ्गमदापहारम् नारायणप्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथं वाराणसीपुरपतिं भज विश्वनाथम्। वाचामगोचरमनेक गुणस्वरूपं वागीशविष्णुसुरसेवित पादपीठम् वामेन विग्रहवरेण कलत्रवन्तम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम्। भूताधिपं भुजगभूषण भूषिताङ्गं व्याघ्राजिनाम्बरधरं जटिलं त्रिनेत्रं पाशाङ्कुशाभयवरप्रदशूलपाणिम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम्। शीतांशुशोभितकिरीट विराजमानम् भालेक्षणान्
सुरकर्णपूरम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम्। पञ्चाननं दुरितमत्तमतङ्गजानां नागान्तकं मनुजपुङ्गवपन्नगानां दावानलं मरणशोकजराटवीणां वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयम् नादात्मकं सकलनिष्कलमात्मरूपम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम्। रागादिदोषरहितं स्वजनानुरागं वैराग्यशान्तिनिलयं गिरिजासहायं रागादिदोषरहितं स्वजनानुरागम् वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यसुभगं गरलाभिरामम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम् भज विश्वनाथम् भज विश्वनाथम्। वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यसुभगं गरलाभिरामम्
वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम् भज विश्वनाथम् भज विश्वनाथम्। नित्यानंद करी वराभयकरी सौंदर्य रत्नाकरी निर्धूताखिल घोर पावन करी प्रत्यक्ष माहेश्वरी प्रालेयाचल वंश पावन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी नानारत्न विचित्रभूषण करी हेमांबराडंबरी मुक्ताहार विलंबमान विलसद वक्षोज कुंभांतरी काश्मीरा गुरुवासिता रुचिकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी योगानंद करी रिपुक्षय करी धर्मार्थ निष्ठा करी चंद्रार्कानल भासमान लहरी त्रैलोक्य रक्षा करी सर्वैश्वर्य समस्त वांछित करी काशीपुराधीश्वरी भिक्षां देहि कृपावलंबन करी मातान्नपूर्णेश्वरी कैलासाचलकन्दरालय करी गौरी ह्युमा शंकरी कौमारी निगमार्थ गोचर करी
ओंकार बीजाक्षरी मोक्षद्वारकपाटपाटनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। दृश्यादृश्य प्रभूत पावनकरी ब्रह्मांड भांडोदरी लीलानाटन सूत्र भेदनकरी विज्ञान दीपांकुरी श्री विश्वेश मनः प्रसादनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी उर्वी सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी वेणी नीलसमानकुन्तलहरी नित्यान्नदानेश्वरी सर्वानन्दकरी दशाशुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। आदिक्षान्त समस्तवर्णनकरी शम्भो स्त्रीभावाकरी काश्मीरात्रिजनेश्वरी त्रिलहरी नित्याङ्कुरा शर्वरी कामाकाङ्क्षकरी जनोदयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी दर्वी स्वर्णविचित्ररत्नखचिता दक्षे करे संस्थिता वामे स्वादुपयोधरी सहचरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी दृशाशुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी।
चन्द्रार्कानलकोटिकोटिसदृशा चन्द्रांशुबिम्बाधरी चन्द्रार्काग्निसमानकुण्डलधरी चन्द्रार्कवर्णेश्वरी मालापुस्तकपाशकाङ्कुशधरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी क्षत्रत्राणकरी महाभयकरी माता कृपासागरी साक्षान्मोक्षकरी सदाशिवकरी विश्वेश्वर श्रीधरी दक्षाक्रन्दकरी निरामयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता मे पार्वती देवी पिता देवो महेश्वर बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् डमरुहर कर बाज बाज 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 त्रिशूलधरयंग भस्म भूषण व्यालमाला गल विराज त्रिशूलधरयंग भस्म भूषण व्यालमाला गल विराज डमरुहर कर बाज बाज डमरुहर कर बाज बाज डमरुहर कर बाज बाज
पंचवदन पिनाकधर शिव पंचवदन पिनाकधर शिव वृषभवाहन भूतनाथ पंचवदन पिनाकधर शिव वृषभवाहन भूतनाथ रुण्डमुण्ड गलविराजित रुण्डमुण्ड गलविराजित अजर अमर दिगंबर रुण्डमुण्ड गलविराजित अजर अमर दिगंबर डमरू हर कर बाज बाज पंचवदन पिनाकधर शिव वृषभवाहन भूतनाथ पंचवदन पिनाकधर शिव वृषभवाहन भूतनाथ रुण्डमुण्ड गलविराजित अजर अमर दिगंबर डमरू हर कर बाज बाज डमरू हर कर बाज बाज त्रिशूलधर यंग भस्म भूषण त्रिशूलधर यंग भस्म भूषण व्यालमाला गलविराज त्रिशूलधर यंग भस्म भूषण व्यालमाला गलविराज डमरू हर कर बाज बाज डमरू हर कर बाज बाज डमरू हर कर बाज बाज